अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः एकविंशतिरित्येष स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च। मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः। अथ श्रीसूर्यस्तोत्रम्। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः। लोकप्रकाशकः श्रीमाल् लोकचक्षुर्महेश्वरः। लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः। तपनस्तापनश्चैव शुचिः सप्ताश्ववाहनः। गभस्तिहस्तो ब्रह्मा च सर्वदेवनमस्कृतः। 21 स्तव इष्टः सदा रवेः।